अथ 15 सर्गाः। सीतादर्शनम्। सवीक्षमाणस्तत्रस्थो मार्गमाणश्च मैथिलीम् अवेक्षमाणश्च महीं सर्वां तामन्ववैक्षत। सन्तानकलताभिश्च पादपैरुपशोभितां दिव्यगन्धरसोपेतां सर्वतः समलङ्कृतां तां सनन्दनसङ्काशां मृगपक्षिभिरावृतां हर्म्यप्रासादसम्बाधां कोकिलाकुलनिस्वनां काञ्चनोत्पलपद्माभिर्वापीभिरुपशोभितां बह्वासनकुथोपेतां बहुभूमिगृहायुतां सर्वर्तुः कुसुमैरम्यां फलवद्भिश्च पादपैः पुष्पितानामशोकानां श्रिया सूर्योदयप्रभां प्रदीप्तामिव तत्रस्थो मारुतिः समुदैक्षत। निष्पत्रशाखां विहगैः क्रियमाणामिवासकृत् विनिष्पतद्भिः शतशश्चित्रैः पुष्पावतंसकैः आमूलपुष्पनिचितैरशोकैशोकनाशनैः पुष्पभारातिभारैश्च स्पृशद्भिरिव मेदिनीं कर्णिकारैः कुसुमितैः किंशुकैश्च सुपुष्पितैः सदेशः प्रभया तेषां प्रदीप्त इव सर्वतः पुन्नागा सप्तपर्णाश्च चम्पकोदालकास्तथा विवृद्धमूला बहवः शोभन्ते स्म सुपुष्पिताः शातकुम्भनिभाः केचिदग्निशिखोपमाः नीलाञ्जननिभाः केचित् तत्राशोकाः सहस्रशः नन्दनं विविधोद्यानं चित्रं चैत्ररथं यथा अतिवृत्तमिवाचिन्त्यं दिव्यं रम्यं श्रियावृतं द्वितीयमिव चाकाशं पुष्पज्योतिर्गणायुतं पुष्परत्नशतैश्चित्रं पञ्चमं सागरं यथा सर्वर्तु पुष्पैर्निचितं पादपैर्मधुगन्धिभिः नानानिनादैरुद्यानं रम्यं मृगगणैर्द्विजैः अनेकगन्धप्रवहं पुण्यगन्धं मनोरमं शैलेन्द्रमिव गन्धाढ्यं द्वितीयं गन्धमादनम् अशोकवनिकायां तु तस्यां वानरपुङ्गवः सददर्शाविदूरस्थं चैत्यप्रासादमुच्छ्रितं मध्ये स्तम्भसहस्रेण स्थितं कैलासपाण्डुरं प्रवालकृतसोपानं तप्तकाञ्चनवेदिकं मुष्णन्तमिव चक्षूंषि द्योतमानमिव श्रिया विमलं प्रांशुभावत्वात् उल्लिखन्तमिवाम्बरम् ततो मलिनसंवीतां राक्षसीभिः समावृताम् उपवासकृशां दीनां निःश्वसन्तीं पुनः पुनः ददर्श शुक्लपक्षादौ चन्द्ररेखामिवामलां मन्दं प्रख्यायमानेन रूपेण रुचिरप्रभां पिनद्धां धूमजालेन शिखामिव विभावसोः पीतेनैकेन संवीतां क्लिष्टेनोत्तमवाससा
सपङ्कामनलङ्कारां विपद्मामिव पद्मिनीं व्रीडितां दुःखसन्तप्तां परिम्लानां तपस्विनीं ग्रहेणाङ्गारकेणेव पीडितामिव रोहिणीम् अश्रुपूर्णमुखीं दीनां कृशाम् अनशनेन च शोकध्यानपरां दीनां नित्यं दुःखपरायणां प्रियं जनमपश्यन्तीं पश्यन्तीं राक्षसीगणं स्वगणेन मृगीं हीनां श्वगणाभिवृतामिव नीलनागाभयावेण्या जघनं गतयैकया नीलया नीरदापाये वनराज्यामहीमिव सुखार्हां दुःखसन्तप्तां व्यसनानामकोविदां तां ददर्श विशालाक्षीम् अधिकं मलिनां कृशां तर्कयामास सीतेति कारणैरुपपादिभिः ह्रियमाणा तदा तेन रक्षसा कामरूपिणा यथा रूपा हि दृष्टा वै यथा रूपेयमङ्गना पूर्णचन्द्राननां शुभ्रूं चारुवृत्तपयोधरां कुर्वतीं प्रभया देवीं सर्वावितिमिरादिशः तां नीलकेशीं बिम्बोष्ठीं सुमध्यां सुप्रतिष्ठितां सीतां पद्मपलाशाक्षीं मन्मथस्य रतिं यथा इष्टां सर्वस्य जगतः पूर्णचन्द्रप्रभामिव भूमौ सुतनुमासीनां नियतामिव तापसीं निःश्वासबहुलां भीरुं भुजगेन्द्रवधूमिव शोकजालेन महता विततेन न राजतीं संसक्तां धूमजालेन शिखामिव विभावसोः तां स्मृतिमिव संदिग्धां ऋद्धिं निपतितामिव विहतामिव च श्रद्धाम् आशां प्रतिहतामिव सोपसर्गां यथा सिद्धिं बुद्धिं सकलुषामिव अभूतेनापवादेन कीर्तिं निपतितामिव रामोपरोधव्यतिथां रक्षोहरणकर्षिताम् अबलां मृगशावाक्षीं वीक्षमाणां ततस्ततः बाष्पाम्बुपरिपूर्णेन कृष्णवक्राक्षिपक्ष्मणा वदनेनाप्रसन्नेन निःश्वसन्तीं पुनः पुनः मलपङ्कधरां दीनां मण्डनार्हाममण्डितां प्रभां नक्षत्रराजस्य कालमेघैरिवावृतां तस्य सन्दिदिहे बुद्धिर्मुहुः सीतां निरीक्ष्यतो आम्नायानामयोगेन विद्यां प्रशिथिलामिव दुःखेन बुबुधे सीतां हनुमाननलङ्कृतां संस्कारेण यथा हीनां वाचमर्थान्तरं गतां तां समीक्ष्य विशालाक्षीं राजपुत्रीमनिन्दितां तर्कयामास सीतेति कारणैरुपपादिभिः वैदेह्यायानि चाङ्गेषु तदा रामोऽन्वकीर्तयत् तान्याभरणजालानि शाखाशोभिन्यलक्षयत् सुकृतौ कर्णवेष्टौ च श्वदंष्ट्रौ च सुसंस्थितौ मणिविद्रुमचित्राणि हस्तेष्वाभरणानि च श्यामानि चिरयुक्तत्वात् तथा संस्थानवन्ति च तान्येवैतानि मन्येऽहं
यानि रामोऽन्वकीर्तयत् तत्र यान्यवहीनानि तान्यहं नोपलक्ष्ये यान्यस्यानावहीनानि तानि मानि न संशयः पीतं कनकपट्टाभं स्रस्तं तद्वसनं शुभम् उत्तरीयं नकासक्तं तदा दृष्टं प्लवङ्गमैः भूषणानि च मुख्यानि दृष्टानि धरणीतले अनयैवापविद्धानि स्वनवन्ति महान्ति च इदं चिरगृहीतत्वात् वसनं क्लिष्टवत्तरं तथापि नूनं तद्वर्णं तथा श्रीमद्यथेतरत् इयं कनकवर्णाङ्गी रामस्य महिषी प्रिया प्रणष्टापि सती यास्य मनसो न प्रणश्यति इयं सा यत्कृते रामश्चतुर्भिः परितप्यते कारुण्येनानृशंस्येन शोकेन मदनेन च स्त्रीप्रणष्टेति कारुण्यात् आश्रितेत्यानृशंस्यतः पत्नी नष्टेति शोकेन प्रियेति मदनेन च अस्या देव्या यथा रूपम् अङ्गप्रत्यङ्गसौष्ठवं रामस्य च यथा रूपं तस्येयम् असिते क्षणा अस्या देव्या मनस्तस्मिंस्तस्य चास्यां प्रतिष्ठितं तेनेयं स च धर्मात्मा मुहूर्तमपि जीवति दुष्करं कृतवान् रामो हीनो यद् अनया प्रभुः धारयत्यात्मनो देहं न शोकेनावसीदति दुष्करं कुरुते रामो य इमां मतकाशिनीं सीतां विना महाबाहुः मुहूर्तमपि जीवति एवं सीतां तदा दृष्ट्वा हृष्टः पवनसम्भवः जगाम मनसा रामं प्रशशंस च तं प्रभुम् इति श्रीमद् रामायणे सुन्दरकाण्डे 15 सर्गाः।